श्री सरस्वत्यै नमः। अस्माभिः अचसन्धि प्रकरणस्थं संधि किं प्रकृतिभाव प्रकरणं किञ्चित् पठितं। तत्रापि प्लुत विधायकं सूत्रं दुराद्धुते च इति दृष्टं। ततः अनन्तरं प्रगृह्य संज्ञक एकं सूत्रं वर्तते, इदुदे द्विवचनं प्रगृह्यं। प्लुत संज्ञा तथा प्रगृह्य संज्ञायाः फलं किं? यस्य यस्य प्लुत संज्ञा अस्ति, यस्य यस्य प्रगृह्य संज्ञा वर्तते, तस्मात् पुरतः यदि अच् आयाति, अच् परे सति नाम स्वर परे सति, तत्र किं संधिकार्यं न कर्तव्यं, नाम किं प्रकृतिभावः कर्तव्यः इति संक्षिप्ततया दृष्टः। अधुना अग्रिमं सूत्रमस्ति, तस्मिन् प्रति गच्छामः। तं प्रति गच्छामः। अदसो मात् इति अग्रिमं सूत्रम्। अदसो मात् तस्य अर्थः कः? अस्मात् नाम किम्? अस्मत् इति शब्दात् परौ यदि इकारः तथा दीर्घ उकारः, इत् इति कथनेन दीर्घ इकारः, ऊत् इति कथनेन दीर्घ उकारः, तस्य का संज्ञा भवति? प्रगृह्य संज्ञा भवति। अधुना प्रगृह्य संज्ञा कर्तुं द्वितीयं सूत्रम् अस्ति, किन्तु एतत् सूत्रं कस्य कृते वैशिष्ट्येन आयाति इति चेत्, अस्मत् शब्दः अस्ति चेत् अस्मत् नाम अदस् शब्द संबंधी मकारात् परं यदि इकारः अस्ति, अदस् शब्द भवेत्, कंडीशन अदस् शब्द संबंधी मकारः भवेत्, मकारात् परं यदि दीर्घ इकारः अस्ति अथवा दीर्घ उकारः अस्ति, तस्य दीर्घ इकारस्य दीर्घ उकारस्य प्रगृह्य संज्ञा भवति इति अर्थः। अवगतः? अदस् शब्द स्यात्, अदस् शब्द संबंधी अपि तत्र मकार उत्तर दीर्घ इकारः अस्ति, मकार उत्तर यदि दीर्घ उकारः अस्ति, तस्य दीर्घ इकारस्य उकारस्य च प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञायाः फलं तु भवन्तः जानन्ति एव, तत्तु स्मरणीयं। प्लुत प्रगृह्या अचि नित्यम् इति सूत्रेण नित्यं किं भवति? प्रकृतिभावः भवति, नाम संधिकार्यं न भवति इति। उदाहरणं किम्? अस्य अदस् शब्द संबंधी मकार उत्तर दीर्घ इकारः कः इति चेत् अमी इति। अमी इति बहुवचनं, प्रथमा विभक्ति बहुवचनम्। अदस् शब्द संबंधिनः पुल्लिङ्गस्य प्रथमा विभक्तेः बहुवचनम् अस्ति। अमी नाम एते सर्वेपि इति अर्थः। अमी ईशाः इति। अधुना अत्र अमी इति शब्दः अस्ति, अदस् शब्दः अस्ति, अदस् शब्दे अपि मकारः अस्ति, मकारात् परं दीर्घः इकारः अस्ति इति कृत्वा तस्य का संज्ञा? प्रगृह्य संज्ञा। यदि प्रगृह्य संज्ञक कश्चन वर्णः अस्ति, तस्मात् परं यदि अच् आयाति चेत् प्लुत प्रगृह्या अचि नित्यम् इति सूत्रेण किं करणीयं? नित्यप्रकृतिभावः कर्तव्यः। अत्र संधिकार्यम् अमीश इति रूपं कदापि न भविष्यति इति अर्थः। केवल अमी ईशा इति अवशिष्यते, तत्र संधिकार्यं न भविष्यति इति अर्थः। अस्तु, अग्रिमम् उदाहरणं। रामकृष्णौ अमू आसाते। अत्र मुख्यम् उदाहरणं किम्? अमू आसाते। अमु इति द्विवचनान्तरूपम्। असौ अमू अमिः, असौ अमू अमी इति। अमु इति अदस् शब्द संबंधी रूपं वर्तते, तत्रापि मकार उत्तर दीर्घ उकारः अस्ति, मकारात् परं दीर्घ उकारः भवेत् इति कंडीशन। अत्र अस्मात् इत्यस्य टिप्पणीं यदि पश्यन्ति तदा तत्र लिखितमस्ति अदस् संबंधिनः मकारात् इति अर्थः, मकारात् परं भवेत् इति अर्थः। मकारात् परं किं भवेत्?
आइदर इकार स्यात् और उकार स्यात्, दीर्घ इकार अथवा दीर्घ उकार। अत्र दीर्घ उकारः अस्ति, तस्मात् परं यदि कश्चन स्वरः आयाति चेत् तत्र सन्धिकार्यं न भविष्यति। केन? लुतप्रगृह्या अचिनित्यम् इति सूत्रेण। तेन किं? रामकृष्णौ अमु आसाते इति भवति। अस्तु, रामकृष्णौ इत्यत्र किमपि भवति वा? औकारात् परं वकारः अस्ति, तत्र किम् अभूत्? रामकृष्णौ अमु इत्यत्र किं सन्धिकार्यं? केन सूत्रेण तत्र आदेशः भवति? नित्य प्रकृति भाव। न न, रामकृष्णौ प्लस अमु इत्यत्र अहं पृच्छामि। रामकृष्ण औ आणि औ प्लस अ किं भवेत्? तत्र रूपं दृष्ट्वा औ प्लस तर्हि अयादि सन्धि, अयादि आदेशः भवति। रामकृष्णौ प्लस अ, अयादि आदेशे किम् उच्यते? एचः। एचः नाम ए, ओ, ऐ, औ। एतेषु परे नाम एतेभ्यः परे यदि अच् वर्तते, अच् तत्र अकारः अस्ति, अच् मध्ये आयाति इति कृत्वा तत्र क्रमेण यथासङ्ख्यमनुदेश्य समानम् इति सूत्रस्य साहाय्येन ऐ, औ, आय्, आव् इति भवन्ति। अत्र तु कृष्णौ इत्यत्र औ इति आसीत्, यथासङ्ख्यमनुदेश्य समानम्, मनुदेशः समानम् इति सूत्रेण आव् इति आदेशः भवति। रामकृष्णावमु, रामकृष्णावमु इति रूपं भवति। अस्तु, अधुना अत्र अस्मात् अथवा अदसो मात् इत्यत्र मात् इति पदं किमर्थं स्थापितम् इति प्रश्नः। अदसः इति एव वक्तव्यमासीत्, मात् इति किमर्थं स्थापितम् इति प्रश्नः। मात् किम् उच्यते? अमुकेत्र नाम पुनः प्रश्नम् एकवारं हिंदी भाषया वदामि। उन्होंने क्या कहा था? अदस शब्द चाहिए, अदस शब्द संबंधी मकार के उत्तर दीर्घ इकार होना चाहिए या दीर्घ उकार होना चाहिए, इकार या उकार। किसके बाद में? मकार के बाद में। तो मकार के बाद में ही क्यों होना चाहिए, या मकार आपने क्यों रखा? ऐसा उनका प्रश्न है। क्या मकार नहीं बोलते तो क्या आपत्ति है, क्या हानि होगी? तो बोलते हैं अमुकेत्र। वस्तुतः अदस इति शब्दस्य एव तत्र अमुके इति रूपं भवति। अकच् प्राक्टेः, अकच् सर्वनाम्ना अकच् प्राक्टेः इति एकं सूत्रं, तेन सूत्रेण अकच् इति आदेशो भूत्वा अमुके इति रूपं साध्यते। यदि मात् इति पदम सूत्रे न स्थाप्यते, यदि उन्होंने मात् इस पद को सूत्र में नहीं रखा, तो ये तो अदस शब्द तो है ही, अदुस शब्द में भी क्या हो जाएगा? उसकी प्रकृति भाव संज्ञा होने लग जाएगी। ठीक है, ऐसा उनका कहना है। तो प्रगृह्य संज्ञा तो यहाँ अपेक्षित नहीं है, इसलिए उन्होंने मकार के बाद क्या होना चाहिए? उकार होना चाहिए, ऐसा उन्होंने कहा अमुकेत्र। यहाँ तो मकार के उत्तर साक्षात उकार नहीं है, दीर्घ वाला उकार नहीं है, इसलिए वहाँ क्या होगा? बाकी इतर जो संधि कार्य है, पूर्व रूप इत्यादि का, वो हो जाएगा, प्रकृति भाव नहीं होगा, ऐसा सरल अर्थ है। एतदेव स्लाइड द्वारा पुनः किंचित तस्य विवरणं करोमि। एतत्तु अस्माभिः अधीतम्। अधुना अग्रिमं मात् किम् इति उच्यते खलु। तत्र अमुके अत्र इत्यस्मिन् उदाहरणे मकारः अस्ति, मकार उत्तर ह्रस्व आकारः दृश्यते, तस्मात् परं के इत्यत्र एकारत्वम् इत्यादिकं तु भवति।
इति कृत्वा मकारात् परं साक्षात् दीर्घ उकारः नास्ति इति कृत्वा तत्र प्रगृह्यसंज्ञा नास्ति। प्रगृह्यसंज्ञा न भवति इति कृत्वा तत्र प्रकृतिभावः अपि न भवति इति। यदि तत्र मात् इति पदं न स्थाप्यते चेत् तत्र प्रगृह्यसंज्ञा भविष्यति। प्रगृह्यसंज्ञां भूत्वा प्रकृतिभावः अपि प्राप्स्यति। तेन अमुकेत्र इत्यत्र पूर्वरूपत्वेन यत् रूपं भवति तन्न भविष्यति, तत्तु अनिष्टं भविष्यति इति कृत्वा तैः मात् इति पदं तत्र सूत्रे स्थापितम्। हमें इष्ट रूप कौन सा है? अमुके अत्र, वहाँ जो अमुकेत्र ऐसा जो रूप होता है ना, वो इष्ट है। उस इष्ट रूप की सिद्धि करने के लिए उन्होंने मात ऐसा पद सूत्र में रखा। इतना सरल अर्थ है, ठीक है। लेकिन और भी एक प्रश्न, अमुके ऐसा जो पद है उसमें न तो दीर्घ इकार है न दीर्घ उकार है, जब उसकी प्रगृह्य संज्ञा होगी तो होगी कैसी? तो बोलते उसमें अनुवृत्ति आती है। किसकी? ईदुदे द्विवचनम प्रगृह्यम, उसकी अनुवृत्ति आती है। और उसके अनुवृत्ति के कारण यहाँ भी अमुके इसमें जो विद्यमान एत्वम है उसकी भी प्रगृह्य संज्ञा होने लगती है। उस संज्ञा का निवारण करने के लिए मात ऐसा पद उन्होंने सूत्र में रखा, ऐसा अर्थ है। यदि अस्मिन् प्रकृति भाव प्रकरणे किंचित क्लेशः वर्तते चेत् तथा मनसि आधिक्यं कष्टं मा भवेत्, त्यजामः। अवगम्यते चेत् उचितमेव। एतत् किंचित किंचित स्पष्टं स्यात्। इतोपि प्रश्नाः सन्ति चेत् निश्चयेन पृच्छन्तु। Two questions. First is Dirgha E and Dirgha Ukar. So, no, let me ask the previous question first. So, we are saying Adas, sorry. So, Adas Shabd. So, we are looking at Adas Shabd, masculine, pulling, striling, and Napunsakling. Is it only Adas Shabd, or are there related words? Like you said, Asmat. What does that mean? Is it the same word or something else? Did I say Asmat? I must have misheard then, because I don't have a deep background, so I catch on to every word. Maybe I misheard. I might have said by I mean Adas Shabdat. अस्मद म्हणाला तुम्ही. Oh, Asmad Shabd. न अस्मत् तु भिन्नः, अदस् इति शब्दः भवेत्, क्षम्यताम्। So okay, so we will stick to only Adas Shabd and then masculine, feminine, and neuter. Is that what you're saying? Correct. Okay. So, all right. So that answers part of my question. अस्मद जी, अस्मद बोलला होता. अच्छा, तो अस्मद् क्षम्यतां, तद् मम दोषः एव। अदस् शब्द वक्तव्यः, कदाचित् प्रमादेन अस्मत् शब्दः आयातः मनसि। अदस् शब्द संबंधी इति वक्तव्यम्। Okay, so only Adas we have to deal with, right? Yes. Now in Adas Shabda, okay. So in Adas Shabda, Dirgha Ikar and Dirgha Ukar. And Makar ending in a Dirgha Ikar and Dirgha Ukar. So I have a small question here. Strilinga Shabdrup, I looked them up. So the Prathama Bahuvachan, Dvitiya Bahuvachan, Amuhu. Does that count as Dirgha because it's ending in a Visarga? Does that matter? Because we are taking Dvivachan, Amu is perfectly fine, but Amuhu, is there a difference? Or lastly there will be Visarga, so it won't get Pragriya Saujna, right? That's what I'm asking. No. Okay. So Visarga is a separate entity, and we will not... There will be Visarga Sandhi rules applicable. Other rules. That is what I wanted. Correct. Okay, got it. So Visarga is not count. Thank you so much. Anything else regarding this? So even though this Matkim ityatra kinchit
क्लिष्टता भवति तत् त्यजतु। तत्पूर्वं यद् उच्यते किम् उच्यते प्रगृह्यसंज्ञा कस्य कस्य भवति प्रगृह्यसंज्ञा विधायकं प्रथमं सूत्रम् इदुदे द्विवचनं प्रगृह्यं द्विवचनसम्बन्धी यदि दीर्घ इकारः अस्ति दीर्घ उकारः अस्ति अथवा एकारः अस्ति तस्य शब्दस्य प्रगृह्यसंज्ञा इति प्रथमं सूत्रं। द्वितीयं सूत्रम् अस्ति इदं सूत्रम् अदसोमात् इति सूत्रम् अपि प्रगृह्यसंज्ञां करोति। कस्य अदशब्दसम्बन्धी तत्र मकार उत्तर दीर्घ इकारः स्यात् अथवा दीर्घ उकारः स्यात् तावदेव स्मरणीयम्। अदशब्दः स्यात् अदशब्दस्य परतः मकार उत्तर इति ग्राहणीय। मकार उत्तर दीर्घ इकारः स्यात् मकार उत्तर दीर्घ उकारः स्यात् इति वक्तव्यं। तथा सति तस्य प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञाया फलं तु भवन्तः जानन्ति एव। प्लुतप्रगृह्य अचिनित्यम् इत्यनेन नित्यप्रकृतिभावः भवति इति अर्थः। अस्तु, अधुना अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रमस्ति चादयो सत्त्वे इति। इदं सूत्रं किं करोति? निपात इति केनचित् पृष्टमासीत् खलु। निपात इत्युक्ते किम् इति प्रश्नः आसीत्। अधुना निपातसंज्ञाविधायकम् इदं सूत्रमस्ति चादयो सत्त्वे इति सूत्रं। तस्य अर्थः कः इति चेत् उच्यते सूत्रार्थः एवमस्ति अद्रव्यार्थाः चादयः निपाताः स्युः इति। मया यदा एतत् सूत्रं पाठितम् आसीत्, किं सूत्रम्? उपसर्गाः क्रियायोगे भुवादयो धातवः इत्यस्मिन् सम्बन्धी भू इति शब्दस्य अर्थद्वयं भवति। क्रियावाची तथा सत्ववाची अथवा द्रव्यवाची इति। नाम किं? द्रव्यवाची नाम किं? यस्य लिङ्गमपि तथा वचनमपि ज्ञायते। यस्य लिङ्गमस्ति यस्य वचनमस्ति तस्य द्रव्य इति संज्ञा भवति। श्रूयते खलु? हरि ओम्। तत्र स्टक् जाताः सर्वाः। यदि श्रूयते चेत् अग्रे सरामि। किं वदनासि आसम्? द्रव्य नाम किं? यस्य लिङ्गं ज्ञायते यस्य वचनं ज्ञायते तस्य द्रव्य इति शब्दः, द्रव्यवाची शब्दः। उदाहरणं भू एव। भू इत्यस्य भूमिः इति अर्थः। स्त्रीलिङ्गं ज्ञायते वचनादिकम् अपि भवति, सः द्रव्यवाचकः भवति। अत्र किम् उच्यते? चादयो सत्त्वे इत्यत्र अद्रव्यार्थाः चादयः इति उच्यते। च आदय इत्युक्ते किम् इति कृत्वा यदि भवतां सकाशे पुस्तकमस्ति लघुसिद्धान्तकौमुदी, तत्र पेज् नम्बर् 78 पेज् नम्बर् अत्र दर्शयामि, क्षम्यतां, 78 सम्बुद्धौ। एकनिमेषमः। 78 कुत्र अस्ति? तत्र अव्ययीभावप्रकरणे भवेत्। सम्बुद्धौ शाकल्यस्ते तावनार्षे वा मय उङो वो वा। न अधुना अस्माभिः चादयो सत्त्वे इति सूत्रं पठ्यते खलु। तत्र चादिगणः कः तद्विषये अहं भवान् अष्टसप्तति उक्तवान् न? पृष्ठ अष्टसप्तति करेक्ट्। अष्टसप्तति उपरि द्वौ सूत्र अस्ति। एकनिमेषमः। अव्ययीभावप्रकरणम् अस्ति। अव्ययीभावप्रकरणे चादिगणः दर्श्यते। अरे कियत् दूरमस्ति यत्? किञ्चित् अवशिष्टम्। इदमस्ति प्रकरणं। तत्र अयं गणः वर्तते, पश्यन्तु। चादिगण नाम किम् इति सर्वेपि शब्दाः तस्मिन् गणे भवन्ति।
च आदि येषां सह चादिगणः च वा ह अह एव एवं नूनं शश्वत् युगपद् भूयस् कूपत् कुवित् नेत् चेत् चनच्चिच्च एतत् सर्वं ग्राह्यं सः चादिगणः उच्यते। पेज् नम्बर् भवन्तः क्षम्यतां, पेज् नम्बर् तु अस्य भिन्नः वर्तते, मम पुस्तकस्य भिन्नः वर्तते, तदपि दर्शयामि, अन्यथा वदिष्यन्ति अरे एषः किमपि वदति। पश्यन्तु, 8सप्ततिः इति अस्ति, अत्र तु अस्य पुस्तकस्य तु भिन्नः जातः, अस्य न मम पुस्तके 4सप्ततिः 8सप्तति उपरि अपि नास्ति। एवम् अस्तु, किन्तु चादिगणः स्मर्तव्यः तावदेव। चादिगणे एते सर्वेपि शब्दाः आगच्छन्ति। अधुना इदं गणं मनसि निधाय वयं पुनः सूत्रार्थं प्रति गच्छामः। पुस्तकमस्ति इति कृत्वा अहं वदामि पुस्तकं स्थापयन्तु, यदा यदा आवश्यकता भवति तदा तदा उद्घाट्य पश्यन्तु। आमां, मम समीपे अस्ति, अस्तु, अहं पश्यामि। अधुना चादिगणस्थाः ये ये शब्दाः भवन्ति तेषां शब्दानां निपातसंज्ञा भवति इति अर्थः। किन्तु कीदृशाः शब्दाः उच्यन्ते? अद्रव्यार्थाः। अद्रव्यार्थाः नाम किं? चादिगणे तादृशाः शब्दाः सन्ति येषाम् अव्ययम् इति अपि संज्ञा भवति, येषां डिक्लेन्शन् अपि भवति। नाम चादिगणे द्विप्रकारकाः शब्दाः। चकार नाम एकं शब्दं वदामि, पशु इति शब्दः तत्र आयाति। पशु, पशु इति शब्दः अव्ययवाची अपि अस्ति। पशु इति शब्दः द्रव्यवाची अपि अस्ति। द्रव्यवाची नाम किं? यस्य डिक्लेन्शन् कर्तुं शक्यते, नाम द्रव्यवाची वर्तते। तथा अव्ययवाची यद् भवति सः अद्रव्य, न द्रव्य, यस्य डिक्लेन्शन् न कर्तुं शक्यते सः अद्रव्य वाची। अधुना किम्? अद्रव्यार्थाः चादयः निपातः स्यात् अथवा निपाताः स्युः, तेषां शब्दानां निपातसंज्ञा भवेत्। अधुना पुनः पश्यन्तु, पशु शब्द के मैंने दो अर्थ बताए। जिसका डिक्लेंशन होता है उसका प्राणी ऐसा एक अर्थ होता है, और दूसरा पशु शब्द का अर्थ सम्यक ऐसा कुछ होता है। सम्यक, शायद ये मैं करेक्ट हूँ तो जिसका डिक्लेंशन होता है ना उसका एक भिन्न नाम है द्रव्य। जिसका डिक्लेंशन नहीं होता उसको अद्रव्य कहेंगे, अव्यय कहेंगे, अद्रव्य कहेंगे। तो अद्रव्यार्थ यदि पशु शब्द है तो उसकी क्या संज्ञा हो जाएगी? निपात संज्ञा होगी। और जिसका डिक्लेंशन होता है उसकी तो निपात संज्ञा नहीं होगी, ऐसा ही उनका अर्थ है। ठीक, अभी इस निपात संज्ञा का फल क्या होगा उसके विषय में आगे कहा जाएगा। निपात एकाचनांग इति उस सूत्र में उसका उपयोग होगा। उसके बाद फिर से उन्होंने एक गण वहाँ रखा है, प्रादयः। प्रादयः प्रादिगण में भी जिसका डिक्लेंशन नहीं होता ऐसे जो शब्द है, एतेपि तथा इति कथनेन किम, जिसका डिक्लेंशन नहीं होता, जो अद्रव्यार्थ शब्द है उनकी क्या संज्ञा होगी? निपात संज्ञा होगी। तो निपात संज्ञा करने वाला चादयो असत्वे एक सूत्र है, प्रादयः ये भी एक सूत्र है। दोनों सूत्रों से निपात संज्ञा होगी। निपात संज्ञा किसकी होती है? जो अद्रव्यार्थ है। अद्रव्यार्थ मतलब क्या? जिसका डिक्लेंशन नहीं होता। ठीक है, अभी इसका यूज क्या है, इतना क्यों किया उन्होंने? तो बोलते हैं प्रादय मतलब जानते हो ना, प्र, परा, अप, सम, अनु, अव, निस, निर, दुस, दुर, वि, आंग, नि, अधि, अपि, अति, सु, उत, अभि, प्रति इति प्रादिगणः। प्रादिगणे अपि येषाम् अव्ययसंज्ञा अस्ति, अद्रव्यार्थ ये भवन्ति तेषां निपातसंज्ञा भवेत् इति अवगन्तव्यम्। अस्तु, निपातसंज्ञायाः फलं किम् उच्यते? निपात एकाजनाङ् इति। तस्य अर्थः कः? निपात यदि कश्चन भवति तस्मिन् निपातेषु अपि
यस्मिन् एक एव अच् वर्तते तादृशः एक अच् तस्मिन् तस्य एकमेव निपातस्य प्रगृह्यसंज्ञा भवति। अधुना निपात एकाजनां यस्य यस्य निपातसंज्ञा अस्ति तत्रापि निपातसंज्ञकाः प्रादिगण अपि वर्तते तथा निपातसंज्ञकाः चादिगण अपि वर्तते। तत्र चादिगणेषु तथा प्रादिगणेषु केवल एक अच जिसमें है, जिसमें केवल एक अच मतलब एक स्वर है, वैसे स्वरों की, वैसे शब्दों की क्या संज्ञा हो जाएगी? प्रगृह्य संज्ञा हो जाएगी। उदाहरण क्या है? बोलते हैं ई। ई ये कौन से गण में आता है? चादी गण में पढ़ा जाता है। परपरा अपसमानु अवनि स्निर दुस दुर्वी आंगनी अधि अपि अति सूत अभि प्रति परि उप। प्रादिगण में तो नहीं आता, प्रादिगण में नहीं आता, इसलिए वो चादिगण में तो होगा ही होगा। तो कहाँ है? फिर से देखते हैं, चादिगण को जाते हैं। 74 राइट? अरे 74 हाँ, अत्र चादिगणः वर्तते। चादिगणे कः द्रष्टव्य? इकार द्रष्टव्य। च वाह अत्र नास्ति, अत्र नास्ति इति कृत्वा अग्रिमे पृष्ठे भवेत्। अस्तु, अत्र अस्ति, पश्यन्तु। अ आ इ अत्र इकारः आगतः। सः अपि कस्मिन् गणे भवति? चादिगणे आगच्छति। अयं सम्पूर्णः चादिगणः। पश्यन्तु, आदि चादिरप्याकृतिगणः इति यावत् ये शब्दाः अत्र भवन्ति तेषां सर्वेषां निपात इति संज्ञा एका संज्ञा भवति। निपात संज्ञा तु अस्ति, किन्तु निपातेषु अपि यस्मिन् केवल एक एव अच् वर्तते, यस्मिन् शब्दे केवल एकः स्वरः विद्यते, नाम अकारः, अस्य प्रगृह्य संज्ञा भवति। आकारः अस्य निपात संज्ञा अपि अस्ति, प्रगृह्य संज्ञा अपि अस्ति। इकारस्य निपात संज्ञा अपि अस्ति, प्रगृह्य संज्ञा अपि अस्ति। इकार दीर्घ इकार तथैव अवगन्तव्यं। पशु इत्यस्य निपात संज्ञा अस्ति, किन्तु प्रगृह्य संज्ञा न भविष्यति। कस्मात्? तत्र तु अच् द्वयम् अस्ति। अवगतम्? प्रगृह्य संज्ञा कस्य भवति? निपात संज्ञा यस्य अस्ति, पुनः यस्य यस्मिन् निपाते केवल एक एव स्वरः विद्यते, तथा अवगन्तव्यम्। हाँ, अस्तु, पुनः सूत्रार्थं प्रति गच्छामः। प्रकरणं शीघ्रं शीघ्रं समापनीयम्, अन्यथा भवन्तः वदिष्यन्ति किं प्रचलति एतत् सर्वं। कुत्र अस्ति एतत्? हाँ, एतद् लब्धम्। इन्द्रः, अयम् इकारः कस्मिन् गणे पठ्यते? चादिगणे पठ्यते। चादिगणे यदा पठ्यते तदा चादयो सत्वे, चादयः असत्वे। तस्य अर्थः कः? इकारः यदि अद्रव्यार्थवाचक अस्ति, अद्रव्यार्थ नाम यस्य डिक्लेन्शन् न भवति, तदा तस्य का संज्ञा भवति? निपात इति संज्ञा भवति। अस्तु, तस्य निपात संज्ञा कृता। निपात संज्ञायाः फलं किम्? उच्यते निपात संज्ञकेषु अपि यस्मिन् केवल एक अच् वर्तते, इकार इत्यस्मिन् शब्दे केवल एक अच् वर्तते इति कृत्वा तस्य पुनः का संज्ञा भवति? प्रगृह्य संज्ञा भवति। अस्तु, तस्य अयं निपातः अपि अस्ति, अयम् एव इकारः प्रगृह्य संज्ञक अपि अस्ति। प्रगृह्य संज्ञकात् शब्दात् परे यदि अच् आयाति चेत् तत्र लुतप्रगृह्या अचि नित्यम् इति सूत्रेण नित्यः प्रकृतिभावः भवति इति अर्थः। सन्धिकार्यं न भविष्यति इति अर्थः। 9 इति टिप्पणीं पश्यामः। इ इति विस्मये,
ओ इंद्र इत्यस्मिन् अर्थे। तो जब जब केरल के लोग इसका बड़ा प्रयोग करते, ई ऐसा करके, वो जब जब उनको विस्मय होता है ना तो ऐसा प्रयोग करते। अरे, हम बोलते अरे, आप सडनली आ गए, वो बोलेंगे ई इंद्र, ऐसा। एंड आगे का वो ये स्वर है, वो स्वर भी चादिगण में पढ़ा गया है, इसी कारण उसकी क्या निपात संज्ञा हो जाएगी, चादयो असत्वे इति सूत्रेण तस्य निपात संज्ञा वर्तते। निपात संज्ञकेषु यदि सः एक अच वर्तते चेत् निपात एका जनांग इति सूत्रेण तत्र किं भविष्यति, प्रगृह्य संज्ञा भविष्यति। प्रगृह्य संज्ञायाः फलं किं, प्लुत प्रगृह्या अचि नित्यम इति सूत्रेण नित्यः प्रकृतिभावः उमेशः। ओ, तो ये उमेश है इस अर्थ में। उ इत्यस्य किम कः अर्थः, वितर्के। ओ अच्छा, तो ये महादेव है इस अर्थ में। इकार का विस्मयवाचक अर्थ होता है, उकार का वितर्क अर्थ होता है। अच्छा, यही है भगवान शिव, ऐसा करके। ठीक है, अभी फिर से शंका आती है। शंका ऐसी है, निपात एक अच अनांग, अनांग ऐसा पद यूज किया, आंग न इति अनांग। तो बोलते हैं आंग, इसकी निपात संज्ञा भी है, अनांग इसमें जो विद्यमान आंग पद आता है, आंग इसकी गिनती प्रादिगण में भी होती है और चादिगण में भी होती है। प्रादिगण में कहा प्र परा अपसम अनु अवनिस निर्दुस दुर्वि आंग, तो प्रादिगण में भी आ गया, उसमें निपात संज्ञा हो गई। और हमने जो अभी गण देखा 74, राइट, उसमें भी उसकी गिनती आ जाती है। एक बार देख ही लेते हैं। अच्छा, आकृतिगण है। आकृतिगण नाम यदि तत्र अधिकानि पदानि न दत्तानि न प्रदत्तानि चेत् तेषामपि समायोजनं तस्मिन् गणे क्रियते। चत्वारः टिप्पणी किं वर्तते तद्यथा इति सर्वेपि शब्दाः तत्र सम्मिलिता भवन्ति। आंग इति शब्दः अपि चादिगणे आयाति इति अर्थः। केन, आकृतिगणः। आकृतिगण मतलब यदि कुछ शब्दों का, इन शब्दों के अलावा जो ऊपर बताए गए हैं उन शब्दों के अलावा यदि कुछ शब्द नहीं दिखाई पड़ते लेकिन आकृतिगण से उसका ग्रहण करना चाहिए, ऐसा पाणिनि जी का कुछ लॉजिक है। जब जब उनको जरूरत पड़ती है तो वो आकृतिगण ऐसा शब्द वहाँ रखते हैं, तो बहुत समय पे आपको बहुत बार दिखाई पड़ेगा। तो उस आकृतिगण के आधार पर हम क्या करेंगे, अब आंग को चादिगण में भी रखेंगे। ठीक है, तो सूत्र का अर्थ यदि स्पष्ट है और जो लास्ट पार्ट बचा है उसके विषय में मैं अभी कंफ्यूजन, एक तो बढ़ाना नहीं चाहता, बढ़ाया तो भी उसका निवारण अभी नहीं हो सकता, 4 ही मिनट अवशिष्ट है, तो इसको अगली वाली कक्षा में देखेंगे, है ना। सूत्र का अर्थ फिर से एक बार बता देता हूँ। सूत्र का अर्थ है निपात, जिनकी जिनकी निपात संज्ञा है। निपात संज्ञा किस किस सूत्र से होती है, चादयो सत्वे, चादिगण में पढ़े गए जो भी अद्रव्यार्थ जिनका डिक्लेरेशन नहीं होता, मतलब जो अव्ययवाची शब्द है उनकी निपात संज्ञा होती है।
प्रादिगण में भी जो अद्रव्यार्थ शब्द है उनकी निपात संज्ञा होती है। ऐसे निपात शब्दों में भी जिसमें केवल एक ही स्वर है, ऐसे स्वरों की क्या प्रगृह्य संज्ञा हो जाती है। उसके आधार पर ई, उ, अ, आ, ई, उ सबकी प्रगृह्य संज्ञा हो जाती है। लेकिन उसमें फिर से ही आंग जो आता है ना, आंग वर्ज ऐसा शब्द उन्होंने सूत्र में रखा। आंग वर्ज, इसका अर्थ किया आंग वर्ज, लेकिन मूल शब्द क्या है? अनांग। न आंग इति अनांग। ठीक है, लेकिन वो सूत्र अनांग रखने की क्या जरूरत है, ऐसा करके उनका प्रश्न रहेगा। तो उस आंग शब्द के अर्थ कितने होते हैं, किस अर्थ में उसको लेना चाहिए, किस अर्थ में नहीं लेना चाहिए, उसके लिए अधिक विचार है। इन दो पंक्तियों को हम अगली क्लास में देखेंगे और ये प्रकरण शायद अगली क्लास में समाप्त कर पाएंगे हम। ठीक है जी। श्वः वर्गः भविष्यति वा? श्वः कः वासरः? शुक्रवासर वा? अच्छा ओके। शनिवासरेण करणीयः। सोमवासरे, हाँ अग्रिमे सप्ताहे। सप्ताहे, अग्रिमे सप्ताहे भविष्यति। धन्यवादः। इतोपि किमपि एतस्मिन् सूत्रविषये अस्ति चेत् दर्शयामि। एकनिमेषम्। अस्तु, अत्र अस्ति। निमेषद्वयमस्ति खलु। अस्तु, एतत् सर्वं भवन्तः पश्यन्तु। अच्छा, पृष्ठक्रमाङ्कः मम पुस्तकद्वयमस्ति मम सकाशे, तस्मिन् अयम् एकः क्रमाङ्कः, पृष्ठक्रमाङ्कः। अस्तु, तृतीया पङ्क्तिः वर्तते। पृष्ठक्रमाङ्कः 470 इति भवन्तः स्थापयन्तु, भवतां पुस्तके यथा अस्ति तथा। अद्रव्यार्थ इत्यस्य अर्थः चादयो सत्वे, चादयो सत्वे, चादिगणः, क्षम्यताम्। अस्तु, तत्र अद्रव्यार्थ इत्यस्य अर्थः पुनः लिखितः वर्तते। 75 उपरि। हाँ, तत् पृष्ठं स्यात् भवतां पुस्तके। मम पुस्तके 74 वर्तते। अद्रव्यार्थः नाम किं? यस्य वचनमपि नास्ति, यस्य लिंगमपि नास्ति, नाम यस्य अव्यय संज्ञा, अव्यय तथा द्रव्य, ऐसा अर्थ ध्यान में रखिएगा। उदाहरण रखा मैंने, पशु ऐसा शब्द है। पशु शब्द का प्राणी एक अर्थ होता है और दूसरा पशु शब्द का अर्थ होता है सम्यक। कथम अस्ति? पशु अस्मि इति वक्तुं शक्यते विनोदार्थं। पशु अस्मि नाम किं? सम्यक् अस्मि इति अर्थः। अस्तु, एतयोः पशु इत्यस्य शब्दः प्राणी इत्यस्मिन् अर्थे अस्ति चेत् तस्य द्रव्य इति संज्ञा भवति। यदि सः प्राणी अर्थक नास्ति, सम्यक् इति अर्थे अस्ति चेत् तस्य का संज्ञा? निपात संज्ञा इति। यस्य निपात संज्ञा भवति तस्य प्रगृह्य संज्ञा भवति इति अर्थः। प्रादयः भवन्तः जानन्ति, प्रपरापसमानुअवनिस्निर् इत्यादिकं, तेषामपि प्रादय इत्यनेन निपात संज्ञा भवति। निपातय का जनां एतत् अर्थं तु अस्माभिः दृष्टः एव। तत्र इ इन्द्र, तस्य उदाहरणस्य अत्र सम्यक्तया प्रतिपादनं कृतम्। इ इन्द्र इत्यस्य इ यः वर्णः, तस्य चादयो सत्वे इत्यनेन निपात संज्ञा भवति। तथा निपात एका जनां इत्यनेन प्रगृह्य संज्ञा। प्रगृह्य संज्ञायाः फलं किं? द्युतप्रगृह्या अचिनित्यम् इति। एवमेव पुनः अत्र आङ् इति किमर्थं स्थापितं, तस्मिन् विषये किञ्चित् निर्मितम् अस्ति, किन्तु तत् अग्रिमे सप्ताहे पश्यामः। धन्यवादः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्ति शान्ति शान्तिः। हरिः ओम श्री